भवप्रत्ययो विदेह प्रकृतिलयानाम् इति खलु सूत्रं। तर्हि तत्र भवः प्रत्ययः यस्य सः भवप्रत्ययः इति, अर्थात् भवः एव प्रत्ययः। संस्कृते तावत् भव इति शब्दस्य अर्थः जन्म इत्यपि भवति, अविद्या इत्यपि भवति। यथा वाचस्पतिमिश्रैः कथितं भव इति अविद्या भवति इति, अज्ञानं भवति। तर्हि अविद्यावशात् येषां समाधि अवस्था भवति तर्हि तद् भवप्रत्ययः असम्प्रज्ञातसमाधिरिति। इयम् अवस्था केषां भवति? विदेह प्रकृतिलयानां। विदेहाः प्रकृतिलयाश्च विदेह प्रकृतिलयाः इति। अत्र विदेहाः ते प्रकृतिलयाः इति समासः न करणीयः। विदेहाः इति पृथक्, प्रकृतिलयाः इति पृथक्, तथा व्याख्यातम् अस्माकम् आचार्यैः। तथा विदेहाः इति केचन भवन्ति, ते भवप्रत्ययम् असम्प्रज्ञातसमाधिं प्राप्नुवन्ति इति। के ते विदेहाः? देहरहिताः। वस्तुतः स्थूलदेहस्तावत् षाट्कौशिकः भवति, अर्थात् तत्र षट् कोशाः भवन्ति इति। यथा वयं पश्यामः एतत् शरीरं, तर्हि बहिः त्वक् भवति, अस्थीनि भवन्ति, रक्तं भवति, मज्जा भवति, स्नायुः भवति। अनया रीत्या तत्र विभिन्नकोशाः भवन्ति। तर्हि एतादृशकोशैः निर्मितम् एतत् शरीरम्, एतत् वस्तुतः देहरूपेण कथ्यते। तर्हि विदेहाः अर्थात् देहरहिताः ये केचन एवम् उपासनां कृत्वा अग्रे देहमेव न प्राप्नुवन्ति, परन्तु असम्प्रज्ञातसमाधिं प्राप्य आनन्दावस्थायामेव भवन्ति, ते विदेहाः। तेषाम् असम्प्रज्ञातसमाधिः तावत् भवप्रत्ययः अर्थात् अविद्याकारणेन जातः इति। एवमेव केचन उपासकाः भवन्ति प्रकृतिलयाः इति। प्रकृतौ लयः प्रकृतिलयः, सः येषां ते प्रकृतिलयाः इति। अर्थात् ये केचन उपासकाः प्रकृतिं, प्रकृतेः किञ्चन तत्त्वं वा उपासमानाः तत्रैव अन्ते लीयन्ते, लयं प्राप्नुवन्ति, तर्हि ते प्रकृतिलयाः भवन्ति। एवं विभिन्नाः उपासकाः अस्मासु वर्तन्ते। केचन एवम् उपासनां कृत्वा विदेहत्वं प्राप्नुयुः, यथा देवादयः। केचन एवं प्रकृतेः तत्त्वमेकम् उपास्य ततः तत्र लयं प्राप्नुयुः। एवं विदेहाः प्रकृतिलयाश्च भवन्ति। एतेषाम् असम्प्रज्ञातसमाधिः भवप्रत्ययः भवति इति। एषा गाथा तावत् तेषाम्, अर्थात् ये देवादयः भवन्ति, विशिष्टाः अधिकारिणः भवन्ति तेषां। परन्तु सामान्यानां कृते, मन्दाधिकारिणां कृते तावत् कश्चन उपायः कथनीयः। अतः तत्रैव पुनः कथयन्ति यत् श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषां। श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषाम् इति सूत्रम्। अत्र इतरेषाम् अर्थात् विदेह प्रकृतिलयेभ्यः भिन्नानां तेषां कृते तावत् कश्चन उपायप्रत्ययो भवति। अर्थात् ते यथा जन्मना, ते यथा अविद्यया असम्प्रज्ञातसमाधिं प्राप्नुवन्ति, तथा वयं प्राप्तुं न शक्नुमः। अस्मत्सदृशाः जीवाः तावत् एतत् शरीरं प्राप्य अत्र विभिन्नान् उपायान् यदि अनुतिष्ठेरन्, तर्हि तेभ्यः उपायेभ्यः ते असम्प्रज्ञातसमाधिं प्राप्तुं शक्नुयुः। अतः वदति उपायप्रत्ययः इति। उपायप्रत्ययः अनेन सूत्रेण इदानीं कथितः। श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषां। तर्हि अस्मत्सदृशानां साधकानां कृते अत्र उपायः कथितः। आदौ श्रद्धा इति सर्वेषामपि मूलकारणम्। अत एव वाचस्पतिमिश्राः कथयन्ति श्रद्धा मूलो हि योगः। योगः श्रद्धा मूलः। अर्थात् यावती यादृशी अस्माकं श्रद्धा भवति तादृशं तावत् फलम् अस्माभिः अस्मिन् योगमार्गे प्राप्यते इति। तथैव यो यत् श्रद्धः स एव सः। गीतायामपि कथितं
यत् यस्य यादृशी श्रद्धा भवति सः तादृश एव भवति इति। अतः श्रद्धा इति जननी, श्रद्धा जननी इव कल्याणी योगिनं पाति इति भाष्यम्। अर्थात श्रद्धा तावत् जननी इव कल्याणी मंगलमयी सा योगिनं रक्षति। यस्य योगिनः मनसि श्रद्धा तीव्रा भवेत् सः तया श्रद्धया रक्षितः सन् अग्रे योगमार्गे प्रवर्तितुं शक्नुयात्, समर्थो भवेत् इति। अतः श्रद्धा इति एतस्मात् अस्माकं योगानुष्ठानम् आरब्धम्। श्रद्धा इति एतं शब्दं वयं परिशीलयामः तत्र एवं ज्ञायते यत् श्रत् धा इति। श्रत् इति उपनिषत्सु सत् इत्यस्य अपरं नाम। सत् इत्येव श्रत् इति कथ्यते। एतत् सत् इति धीयते, स्थाप्यते। अर्थात् किमपि एकं तत्त्वं वयम् एतत् सत् इति स्वीकुर्मः तर्हि तत्र अस्माकं मनसि या भावना जाता श्रद्धा इति। तर्हि योगदर्शने कथिताः विषयाः एवं सत्यरूपाः इति यदि तान् वयं सत्यरूपेण स्वीकुर्मः तर्हि तेषां विषये अस्माकं मनसि श्रद्धा जाता इति। तर्हि श्रद्धा एकदा मनसि जाता तर्हि अस्माकं योग्यता काचित् उत्पन्ना इति अस्माभिः भाव्यते। श्रद्धा एवं वर्धिता चेत् अग्रे गत्वा वीर्यं भवति। वीर्यं नाम उत्साहः अथवा उपाय अनुष्ठाने शैघ्र्यं भवति, शीघ्रत्वं भवति। एवं श्रद्धातः अस्माकम् उत्साहः वर्धते, श्रद्धातः अस्माकम् उपायानाम् अनुष्ठाने शीघ्रत्वं भवति, ततः वैराग्यं भवति। अतः वीर्यम् इत्यपि तत्र आवश्यकं। श्रद्धातः वीर्यं जायते। पुनः किं भवति? वीर्येण उत्साहेन स्मृतिर्भवति इति। अर्थात् वस्तुतः योगानुष्ठाने यदि स्मृतिः केवलं चित्तवृत्तिरूपेण स्वीकृता सा चित्तवृत्तिः निरोद्धव्या। अतः कथं चित्तवृत्तिं तत्र दर्शयति निरोद्धव्या इति, अत्र दर्शयति उपायः इति, तर्हि कथम् अत्र विरोधो नास्ति इति शङ्का भवति चेत् इदानीम् एतद् अनुशीलनीयं यत् तत्र या स्मृतिः दर्शिता सा चित्तवृत्तिः, परन्तु सैव चित्तवृत्तिः स्मृतिः उपायोपि भवितुम् अर्हति। परन्तु एतद् अस्माभिः ज्ञातव्यं यत् सा चित्तवृत्तिः अन्तिम अवस्थां यावत् न भवति, मध्ये एव सा चित्तवृत्तिः शीर्यते इति। अतः आदौ वयं चित्तवृत्तिं जानीमः, स्मृतिः इति एका चित्तवृत्तिः इति वयं जानीमः, परन्तु सा चित्तवृत्तिः कथम् अस्माभिः उपयोजनीया इति यदि अस्माभिः परिशील्यते तदा ज्ञायते यत् स्मृतिः अपि अनुकूला भवति कदाचित् तत् लक्ष्यपर्यन्तम् अस्मान् प्रापयितुं। यथा ध्यानं कर्तुं यदा वयम् उपविशामः तस्मिन् ध्याने यदि मन्त्रजपपूर्वकं ध्यानं क्रियते चेत् मन्त्रस्यैव स्मरणं भवतु, सजातीयस्यैव स्मरणं भवतु, विजातीयस्य मा भवतु इति खलु। तर्हि तत्र यदि सजातीयस्य स्मृतिर्न भवति तर्हि तत्र मनः विक्षिप्तं भवति, अर्थात् विषयेषु भिन्नेषु गच्छति, उच्चावचेषु विषयेषु गच्छति। अतः तस्य निरोधार्थम् अस्माभिः स्मृतिः स्वीकरणीया भवति। सा स्मृतिः अस्मान् एकमार्गान् कृत्वा अस्माकं मनः एकाग्रं करोति। अतः सा स्मृतिः निरोद्धव्या, तथापि आदौ तावत् सैव आश्रयणीया यया वयम् अग्रे प्रवर्तितुं शक्नुयाम। अत एव वदन्ति वृत्तयः पञ्चतयः क्लिष्टाः अक्लिष्टाः इति सूत्रेण यत् कथितं तत्र अस्माभिः एतदपि ज्ञातव्यं यत् प्रमाणम् इति चित्तवृत्तिः, प्रत्यक्षम् अनुमानम् आगमः इति चित्तवृत्तिः, परन्तु तत्र सा क्लिष्टापि भवति अक्लिष्टापि भवति। अर्थात् सैव चित्तवृत्तिः कदापि क्लेशकारिका भवति, कदापि क्लेशकारिका न भवति। एवं कुत्र क्लेशकारिका भवेत्? यथा वयं मेघं पश्यामः, साधारणरूपेण मेघं दृष्ट्वा यः कश्चन प्रेयस्याः स्मरणं कुर्यात् तर्हि तत् क्लेशजनकं भवति, तर्हि तत्र सा वृत्तिः क्लिष्टा चित्तवृत्तिः। यदि कश्चन मेघं दृष्ट्वा नीलमेघश्यामं श्रीकृष्णं स्मरेत् तर्हि सा अक्लिष्टा स्मृतिर्भवति, अक्लिष्टा चित्तवृत्तिर्भवति।
अनया रीत्या प्रत्येकम् अपि वृत्तिः क्लिष्टा अक्लिष्टा अपि भवति। भ्रमः इति वस्तुतः यदि रज्जौ सर्पः अनुभूतः तत्र सर्पज्ञानं भ्रमः, परन्तु तस्मात् भ्रमात् सः केवलं दुःखं प्राप्नोति, अतः क्लिष्टा चित्तवृत्तिः। यदि एकस्यां प्रतिमायां सः देवता भावनां कृत्वा आरोप्य तत्र देवतां पश्यति, वस्तुतः एकया दृष्ट्या सोऽपि भ्रमः, परन्तु सा चित्तवृत्तिः अक्लिष्टा, यतः तस्याः चित्तवृत्तेः सः क्लेशान् न प्राप्नोति इति। अनया रीत्या प्रत्येकमपि चित्तवृत्तिः अस्माकम् अनुकूला अपि भवति प्रतिकूला अपि भवति। अतः अत्र श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषाम् इति सूत्रेण एतदपि कथ्यते यत् वृत्तयः पूर्णरूपेण प्रतिकूलाः पूर्णरूपेण हेयाः इत्यपि नास्ति, परन्तु ते कथं तया रीत्या निर्मातव्याः, अस्माकं वृत्तयः कथम् अनुकूलरीत्या परिवर्तनीयाः, तदर्थम् अस्माभिः प्रयत्नः कथं करणीयः इति अत्र निदर्शितं वर्तते। अतः यदा श्रद्धा भवति, श्रद्धा परिपक्वा भवति, श्रद्धा प्रतिष्ठिता भवति, ततः वीर्यं भवति, उत्साहः भवति, साधन अनुष्ठाने अस्माकं महद्बलं भवति। तर्हि अग्रे गत्वा स्मृतिर्भवति, अर्थात् ज्ञातस्य विषयस्य स्मृतिर्भवति, अनुभूतस्य विषयस्य अनुसन्धानं भवति। अनया रीत्या स्मृतिः श्रद्धा वीर्य स्मृति समाधि प्रज्ञा इति। तर्हि स्मृतेः समाधिर्भवति इति। समाधिः इत्यस्य अर्थः यत्र आत्मा अर्थात् अत्र मनः समाधीयते सः समाधिः। तर्हि अत्र यदा श्रद्धया ध्यानार्थम् उपविष्टः, तदनन्तरं तस्य उत्साहः जातः, तदनन्तरं तस्य स्मृतिः अपि स्थिरा अभवत्, ततः तस्य मनः एकाग्रं भूत्वा समाधीयते, समाहितमनः भवति सः योगी। ततः अग्रे समाधेः अग्रे प्रज्ञा भवति, अर्थात् विवेकज्ञानं भवति, नित्यानित्यवस्तुविवेको भवति। एवं प्रज्ञायाः कारणं मूलकारणं तावत् श्रद्धा भवति। एवं श्रद्धातः प्रज्ञा इति अयं क्रमः अत्र स्पष्टरूपेण निर्दिष्टः। एषः उपायप्रत्ययः इति, अर्थात् अस्माभिः सर्वैरपि अनया रीत्या एवं शनैः शनैः श्रद्धा प्राप्तव्या, ततः वीर्यं, ततः स्मृतिः, ततः समाधिः, ततः प्रज्ञा इत्यनया रीत्या वयं यदि गच्छेम तर्हि अस्माकं प्रज्ञापि वर्धेत, ततः अस्माकं योगफलमपि अवश्यमेव सम्पाद्येत इति। तदनन्तरम् इदानीं वयं पश्यामः, एकः अस्माकं समाजे शीघ्रमेव योगफलं प्राप्नोति, अपरः योगफलं न प्राप्नोति। यथा योगवासिष्ठे एका कथा वर्तते। एकः राजा, एका तस्य पत्नी, उभौ अपि योगाभ्यासं कुरुतः। तदा सा राज्ञी शीघ्रमेव योगफलं प्राप्नोति, योग अनुभवं प्राप्नोति। राजा तावत् तत्र मन्दानुष्ठानकारणेन शीघ्रं न प्राप्नोति। तर्हि तस्य मनसि एवं दुःखं भवति यत् आवाभ्याम् एकदैव अनुष्ठानम् आरब्धं, परन्तु एषा शीघ्रमेव योगानुभवं योगफलं प्राप्तवती, मया न प्राप्तम्, अतः अहमेतत् सर्वं त्यक्त्वा अन्यत्र गच्छेयम् इति। तदनन्तरं सः अन्यत्र गच्छति, अरण्ये आश्रमं निर्माति, आश्रमे योगानुष्ठानं करोति। एषा तस्य अवस्थां ज्ञात्वा अदृश्यशरीरा भूत्वा तत्र गत्वा तदनन्तरं पुनः तं कालान्तरे अनुनीय पुनः राज्यम् आनयति इति। तर्हि वयं पश्यामः, यदि चत्वारः एकदैव योगानुष्ठानार्थम् उपविशन्ति तर्हि सर्वैः एकविध एव अनुभवः प्राप्येत इति नास्ति। किमर्थम्? एकैकस्य एकैकः अधिकारः। वयम् अस्माकं योग्यतानुसारम् अस्माकम् अधिकारानुसारं फलं प्राप्नुमः इति। अतः अस्माकं योगसम्प्रदायेपि तेषां तेषां योग्यतानुसारं प्रकाराः भवन्ति जनानां। तत्र मृदु मध्य अधिमात्र इति प्रकाराः। कस्यापि योगिनः
योगसाधकस्य वैराग्यं न्यूनं भवति तर्हि वयं योगसम्प्रदाये वदामः सः मृदुसंवेगः इति। अर्थात् तस्य उत्साहो वा वैराग्यं वा तस्य उपाय अनुष्ठानशीघ्रता वा किञ्चित् न्यूना इति, अतः मृदुसंवेगः। कस्यचन साधकस्य मध्यसंवेगः भवति, अर्थात् तस्य संवेगः मध्यपरिमाणः, नाम तत्र अधिका अपि न भवति न्यूना अपि न भवति, सा श्रद्धा। पुनः अग्रे गत्वा अधिमात्रप्रकारः भवति, अर्थात् तत्र योगिनः मनसि सः उत्साहः तीव्रः भवति, तद् वैराग्यं तीव्रं भवति, निष्ठा भवति, श्रद्धा भवति, तर्हि अधिमात्रयोगी इति तस्य। एवं मृदु मध्य अधिमात्र इति त्रयः प्रकाराः। पुनः तत्रापि मृदुमध्ये अत्यन्तं मृदु भवति चेत् मृदु मृदु, मध्ये भवति चेत् मध्यमृदु, अधिकं भवति चेत् अधिमात्र मृदु इत्यपि भवितुम् अर्हति। तथा मध्येपि मध्य मृदुमध्य मध्यमध्य अधिमात्रमध्य, तथा अधिमात्रेपि अधिमात्रमृदु अधिमात्रमध्य अधिमात्र अधिमात्र इति। एवं 9 प्रकाराः भवन्ति साधकानाम्। अर्थात् अस्मासु योगानुष्ठानं ये कुर्वन्ति तेष्वपि एवं एते प्रकाराः द्रष्टुं शक्याः। अतः एतेषु कस्य कृते समाधिलाभः शीघ्रं भवेत् इत्यत्र एवं कथ्यते इदानीं सूत्रेण तीव्रसंवेगानाम् आसन्नः, तीव्रसंवेगानाम् आसन्नः, अर्थात् तीव्रसंवेगानां समाधिलाभः आसन्नः इति। तीव्रसंवेगानाम् इत्यत्र तीव्रः संवेगः येषां तेषां, येषां साधकानां मनसि संवेगः तीव्रः, उत्साहः अधिकः, श्रद्धा तीव्रा, निष्ठा तीव्रा, ते तीव्रसंवेगाः। यदि एतादृशं परिनिष्ठितं वैराग्यं भवति, परिपूर्णं वैराग्यं भवति, तर्हि तेषां कृते समाधिलाभः आसन्नः, समीपे भवति। अर्थात् ते शीघ्रमेव समाधि अवस्थां प्राप्तुं शक्नुवन्ति इति तीव्रसंवेगानाम् आसन्नः इत्यस्य सूत्रस्य अर्थः 9विधेषु योगिषु। पुनः तत्रापि मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः, एकं सूत्रं, मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः। केवलं वैराग्यं मृदु भवति तर्हि कालान्तरे महता कालेन योगफलं सः प्राप्नुयात्, परन्तु यदि मध्यवैराग्यं भवति किञ्चित् शीघ्रं प्राप्नुयात्। यदि तीव्रवैराग्यं भवति सः शीघ्रतममेव तत् प्राप्नुयात्। अनया रीत्या तीव्रसंवेगानां समाधिः शीघ्रमेव भवति इति उक्त्वा तत्रापि ततोपि विशेषः, अर्थात् शीघ्रं ते प्राप्नुयुः, तेष्वपि इतोपि शीघ्रं केचन प्राप्नुवन्ति। के ते? मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः। अर्थात् यदि तीव्रसंवेगे अपि तीव्रसंवेगः यदि यस्य कस्यचन साधकस्य मनसि भवेत् सः इतोपि शीघ्रं समाधिस्थितिं प्राप्नुयात्। अतः वदति मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः इति। इदानीम् अनया रीत्या संवेगदार्ढ्येन, संवेगस्य बलेन साधकेषु प्रकाराः भवन्ति इति दर्शयित्वा इतः परं मनसः निरोधस्य कारणप्रकारानपि कथयति ईश्वरप्रणिधानाद्वा इति। अत्र चित्तवृत्तिनिरोधस्य बहवः उपायाः भवन्ति, तत्र अयमपि एकः उपायः स्वीकर्तुं शक्यः, परन्तु एषः अतीव समर्थः उपायः, अतः अस्मान् शीघ्रमेव लक्ष्यं प्रति प्रापयेत् इति द्योतयितुम् अत्र वा इति अव्ययः विकल्पार्थकः नास्ति, परन्तु निश्चयार्थकः अस्ति इति बहूनां मतं। तत्र ईश्वरप्रणिधानाद्वा, ईश्वरस्य प्रणिधानम् ईश्वरप्रणिधानम्
तस्मात् ईश्वरप्रणिधानात् इति। तत्र वा इति हि इत्यर्थे, अतः ईश्वरप्रणिधानात् अपि भवति इति। तर्हि ईश्वरस्य प्रणिधानं कुर्मः, तस्मादपि अस्माकं समाधिलाभः भवति, अनन्तरं योगफलं भवति इति। ईश्वरस्य प्रणिधानं नाम किं? प्रणिधानं प्रणिधीयते अस्मिन्, प्रणिधीयते अनेन इति प्रणिधानं। तर्हि अत्र भक्तिविशेषः प्रणिधानं भवति। ईश्वरस्य प्रणिधानम् इत्यस्य अयमर्थः, ईश्वरं प्रति भक्तिविशेषेण वयं योगफलं शीघ्रं प्राप्तुं शक्नुमः इति। अत्र अपरः कश्चन विषयः अस्माभिः स्मर्तव्यः भवति यत् यथा पूर्वमेव उक्तं, तत्र सांख्यदर्शने तावत् 25 तत्त्वानि कथितानि, परन्तु ईश्वरस्य तथा उल्लेखः न कृतः, तथा तत्त्वेषु कुत्रापि गणनं न कृतम्। अतः ईश्वरः सांख्यदर्शने अस्ति वा न वा इति। परन्तु ईश्वरनिरपेक्षमेव तत्र कैवल्यं कथितम्। अर्थात् ईश्वरम् अनपेक्ष्य ईश्वरस्य आवश्यकतां विना वयं विवेकज्ञानेन कैवल्यं प्राप्तुं शक्नुमः इति तत्र प्रतिपादितमिति। अतः तत् परित्यज्य किं वा तस्य अग्रिमस्थाने योगदर्शनं स्थाप्यते, यत् योगदर्शने ईश्वरतत्त्वमेकं प्रतिपादितं, तस्मात् तत्त्वात् वयं कैवल्यं प्राप्नुमः इति ईश्वरस्य तत्रापि कश्चन भागः दर्शितः। अतः सेश्वर सांख्यम् इति योगदर्शनस्य नाम, निरीश्वर सांख्यम् इति कापिलदर्शनस्य नाम। तर्हि तत्र ईश्वरतत्त्वं न प्रदर्शितम्, अतः काचन न्यूनता इव भायात्। अतः तां न्यूनतां परिजिहीर्षुः सूत्रकारः अत्र योगदर्शने एकेन सूत्रेण कथयति, ईश्वरप्रणिधानाद्वा, ईश्वरस्य भक्तिविशेषात् वयं योगफलं प्राप्तुं शक्नुमः इति सूत्रार्थः। तर्हि इदानीम् ईश्वरः कीदृशः, योगदर्शने कीदृशः अभिप्रेतः इति जिज्ञासा भवेत्। अतः अग्रिमसूत्रेण कथ्यते यत् क्लेशकर्म विपाकाशयैः अपरामृष्टः पुरुषविशेष ईश्वरः इति सूत्रम्। क्लेशकर्म विपाकाशयैः अपरामृष्टः ईश्वरः। ईश धातोः वरच् प्रत्ययेन अयं शब्दः निष्पाद्यते। ईश धातोः सामर्थ्यमिति अर्थः, प्रभुत्वमिति अर्थः। अतः ईश्वरः नाम समर्थः, प्रभुः इति। ईश्वरः कीदृशः योगदर्शने? तर्हि स्पष्टं निर्दिश्यते, पुरुषविशेषः। यद्यपि सर्वे जीवाः पुरुषाः, तथापि अत्र पुरुषविशेषः अयम् ईश्वरः इति। अर्थात् जीवाः चैतन्यस्वरूपाः, ईश्वरः अपि चैतन्यमेव, परन्तु तच्चैतन्यम् एतस्मात् विलक्षणं। कीदृशं चैतन्यं तत् ईश्वरचैतन्यं? पुरुषविशेषः। तर्हि कीदृशं वदति? क्लेश कर्म विपाक आशयैः अपरामृष्टः। अर्थात् क्लेशैः अपरामृष्टः, कर्मभिः अपरामृष्टः, कर्म विपाकैः अपरामृष्टः, तथा विपाकजनितवासनाभिः अपरामृष्टः इति एकैकं वयं योजयामः। तर्हि एतस्य सूत्रस्य अर्थं वयं सम्यक् ज्ञातुं शक्नुमः यत् प्रथमं तावत् क्लेशैः अपरामृष्टः पुरुषविशेषः ईश्वरः। क्लेशास्तावत् अविद्या, अस्मिता, राग, द्वेष, अभिनिवेशाः खलु। एते पञ्च क्लेशाः। यथा पूर्वमुक्तं तथा अज्ञानम्, अहङ्कारः, रागः, द्वेषः, अभिनिवेशः इति पञ्च क्लेशाः भवन्ति। अस्मासु ते क्लेशाः दृश्यन्ते। तेषां क्लेशानां कारणेन वयं क्लिश्यामहे, परन्तु ईश्वरस्य तत्र क्लेशानां सम्बन्धो नास्ति। अतः एतैः क्लेशैः अपरामृष्टः, अर्थात् यस्य परामर्शः न भवति सः पुरुषविशेषः ईश्वरः इति। अर्थात् ईश्वरस्य क्लेशैः सह सम्बन्धः नास्ति। यत्र क्लेशाः भवन्ति, क्लेशकारणेन
अग्रे तावत् कर्माणि भवन्ति। अर्थात् यत्र अज्ञानं भवति ततः अहङ्कारः रागः द्वेषो वा भवति, ततः रागात् प्रीतिर्भवति, द्वेषात् पुनः दुःखं भवति। अनया रीत्या सर्वत्रापि क्लेशाः पुनः कर्माणि जनयन्ति, धर्माधर्मादिकं जनयन्ति। पुनः कर्मणां विपाकरूपेण जन्म, आयुः, भोगः इति भवति। अत्र ईश्वरस्य विषये तावत् क्लेशाः कदापि न सन्ति इति कारणेन तत्र कर्माणि न भवन्ति। कर्माणि न भवन्ति चेत् पुनः तदग्रे गत्वा कर्मविपाकोऽपि न भवति। कर्मविपाकः न भवति चेत् विपाकजनिताः वासनाः अपि न भवन्ति। अत्र आशयः इत्यस्य शब्दस्य अर्थः वासना इति। कथम्? आशेरते चित्ते इति आशयाः, वासनाः। वस्तुतः वासना एव खलु चित्ते आशेरते, शयनं कुर्वन्ति, स्थिराः भवन्ति, दृढा भवन्ति। अतः वासनानामेव अत्र निर्देशः आशय इति शब्देन कृतः। एवं कथ्यते यत् दृढभावनया त्यक्तपूर्वापरनिरीक्षणं यदादानं पदार्थानां वासना सा प्रकीर्तिता इति। अर्थात् वासना नाम सा, यस्याः कारणेन जीवः तान् तान् पदार्थान् विना विवेकं प्राप्तुं प्रयत्नं करोति। विवेकं त्यक्त्वा सहसा तत्र मनः प्रवर्तते। अतः यस्याः प्रेरणया मनः तेषु तेषु विषयेषु सहसा प्रवर्तते तत्कारणं नाम वासना। तर्हि अत्र एवं क्लेशः इति मूलकारणं। क्लेशेभ्यः कर्माणि भवन्ति, कर्मभ्यः विपाकाः भवन्ति, विपाकतः पुनः अग्रे वासनाः भवन्ति इति अस्माकं साधारणमनुष्याणां विषये। परन्तु ईश्वरः तैः सर्वैरपि अपरामृष्टः। ईश्वरस्य परामर्शः नास्ति, यतः क्लेशाः न सन्ति। ईश्वरे वयमेवं कल्पयितुं न शक्नुमः यत् ईश्वरे अज्ञानमस्ति, ईश्वरे अहङ्कारः अस्ति, ईश्वरे रागः अस्ति, द्वेषः अस्ति इत्यादिकं सर्वमपि तत्र न सङ्गच्छते। अतः ईश्वरः अपरामृष्टः। क्लेशाः न सन्ति इति कारणेन कर्माणि न भवन्ति, कर्माणि न सन्ति इति कारणेन कर्मफलं न भवति, कर्मफलं नास्ति इति कारणेन वासनाः तत्र न भवन्ति इति एतादृशं शुद्धचैतन्यम् ईश्वरः। यदि तस्मिन् शुद्धचैतन्ये वयम् अस्माकं मनः निदध्मः तर्हि अस्माकं मनः समाहितं भवति, शान्तं भवति, प्रसन्नं भवति इति अनेन सूत्रेण सूच्यते। तत्र निरतिशयं सर्वज्ञत्वबीजम् इति अपरं सूत्रम्। तत्र निरतिशयं सर्वज्ञत्वबीजं, तत्र तस्मिन् ईश्वरे सर्वज्ञत्वबीजं, सर्वज्ञत्वकारणं यदस्ति तत् निरतिशयम्। अर्थात् ईश्वरः सर्वज्ञः, सर्वज्ञः सर्वं जानाति। ईश्वरः सर्वं सर्वदा सर्वत्र जानाति। अतः ईश्वरः सर्वज्ञः। परन्तु ईश्वरे सर्वज्ञत्वस्य यत् कारणमस्ति तत् किं कियत् इति जिज्ञासायाम् एवम् उच्यते यत् तत्र निरतिशयं सर्वज्ञत्वस्य कारणम्। अर्थात् तस्य पुनः अतिशायि तत्त्वं किमपि न भवति। ईश्वरे यादृशं सर्वज्ञत्वम् अस्ति तस्मात् अग्रे अपि सर्वज्ञत्वस्य तत्त्वं किमपि भवेत् इति तु न शक्यते। सर्वज्ञत्वस्य पराकाष्ठा नाम ईश्वरः, तदेव अन्तिमं तत्त्वम् इति। एवं निरतिशयम् अतिशयरहितम् इति सर्वज्ञत्वस्य बीजस्य विशेषणं। बीजं तावत् निरतिशयं भवति इति। तर्हि तद् बीजं किं? तर्हि वदति तद् बीजं नाम सत्वोत्कर्षः। सत्वोत्कर्षवशेन तत्र सर्वज्ञत्वं भवति, सर्वज्ञत्वकारणेन सत्वोत्कर्षो भवति। अयम् अनादिः कश्चन अनादिः सम्बन्धः इति। एवं तत्र ईश्वरे निरतिशयं सर्वज्ञत्वबीजम् इति प्रतिपाद्य वदति अयम् ईश्वरः
पूर्वेषामपि गुरुः कालेन अनवच्छेदात्। ईश्वरः पूर्वेषामपि गुरुः कालेन अनवच्छेदात् इति सूत्रम्। ईश्वरः पूर्वेषामपि गुरुः इति एकं वाक्यं। कस्मात् हेतोः? कालेन अनवच्छेदात् इति। यदा वयं परम्परां पश्यामः तर्हि अस्माकं परम्परायाम् अस्मान् यः साक्षात् पाठयति सः अस्माकं गुरुः। तस्यापि कोऽपि गुरुर्भवति, तस्यापि कोऽपि गुरुर्भवति। अनया रीत्या गुरुपरम्परा भवति खलु। एते सर्वेपि गुरवः, परम्परया सर्वेपि गुरवः। तर्हि कपिलमहर्षिः, तत्र पतञ्जलिमहर्षिः, गौतममहर्षिः, पाणिनिमहर्षिः इति बहवः महर्षयः आसन्। परन्तु एते सर्वेपि कालेन अवच्छिन्नाः, अर्थात् एकस्मिन् कालखण्डे जाताः, अपरस्मिन् कालखण्डे न दृष्टाः। यथा भगवान् गौतमबुद्धः एकस्मिन् कालखण्डे आसीत्, सः गुरुः, तस्य उपदेशाः इदानीमपि स्वीक्रियन्ते, परन्तु सः कालेन अवच्छिन्नः। पतञ्जलिमहर्षिः कालेन अवच्छिन्नः। अपरे गुरवः ये केचन एतदेव शास्त्रं बोधितवन्तः, पाठितवन्तः, ते सर्वेपि कालेन अवच्छिन्नाः, कालेन मर्यादिताः। अवच्छेदः नाम मर्यादा। अतः कालेन एते सर्वेपि अवच्छिन्नाः, मर्यादिताः। परन्तु ईश्वरः चैतन्यरूपेण सर्वकारणकारणरूपेण वर्तते इत्यस्मात् हेतोः सः पूर्वेषां सर्वेषामपि गुरूणां गुरुः। अत एव सः जगद्गुरुः, आद्यगुरुः इति। सः पूर्वेषामपि गुरुः, पूर्वेषाम् आचार्याणाम् अपि गुरुः। अर्थात् यस्मात् ईश्वरतत्त्वात् एते सर्वे महर्षयः एतं योगानुभवं प्राप्तवन्तः, सः ईश्वरः तेषां गुरूणामपि गुरुर्भवति खलु। अतः पूर्वेषामपि गुरुः कालेन अनवच्छेदात्। अर्थात् ईश्वरतत्त्वस्य कालमर्यादा तावत् न भवति। यतः ईश्वरतत्त्वम् एकस्मिन्नेव काले भवति, अपरस्मिन् काले न भवति इति तु नास्ति। भूत, वर्तमान, भविष्यत्कालेषु सर्वेष्वपि कालप्रकारेषु ईश्वरतत्त्वं तावत् नित्यरूपेण भवति इति कारणेन तद् ईश्वरतत्त्वं कालेन अनवच्छिन्नम्। अतः सर्वेषामपि गुरूणां गुरुरूपेण मान्यते इति अनेन सूत्रेण कथ्यते। स पूर्वेषामपि गुरुः कालेन अनवच्छेदात् इति। इदानीम् अग्रिमसूत्रेण कथ्यते ईश्वरस्य अनुभवः, ईश्वरस्य भावना कथं कर्तुं शक्या इति। किञ्चन तद् वाचकं भवति वा, किञ्चन तद् बोधकं भवति वा इति जिज्ञासायाम् इदं सूत्रमस्ति। तस्य वाचकः प्रणवः, तस्य वाचकः प्रणवः। तस्य ईश्वरस्य वाचकः वक्ति इति वाचकः। तस्य ईश्वरस्य स्वरूपं बोधयति। कः बोधयति? प्रणवः, ओङ्कारः। ओङ्कारस्य तादृशं सामर्थ्यं सर्वासु उपनिषत्सु प्रतिपादितं यत् ओङ्कारस्य अनुष्ठानेन, नैरन्तर्येण जपेन च वयम् ईश्वरतत्त्वस्य ज्ञानं प्राप्तुं शक्नुमः इति। केवलं ब्राह्मी स्थितिः काचन तेन प्राप्तुमपि शक्या इति सर्वासु उपनिषत्सु कथितं दृश्यते। अतः वदति तस्य वाचकः प्रणवः इति। ओङ्कारः ईश्वरस्य वाचकः। एतस्मात् ज्ञायते यत् ओङ्कारः वाचकः, ईश्वरः वाच्यः। अतः प्रणवस्य ईश्वरस्य च मध्ये कः सम्बन्धः? वाच्यवाचकसम्बन्धः। वाचकः प्रणवः, वाच्यः ईश्वरः इति। अयं सम्बन्धः अनादिसम्बन्धः। अत एव मुण्डकोपनिषद्यपि मन्त्रो वर्तते, प्रणवो धनुः शरो ह्यात्मा ब्रह्म तल्लक्ष्यमुच्यते अप्रमत्तेन वेद्धव्यं शरवत् तन्मयो भवेत् इति। एवं ईश्वरस्य प्रणवस्य च मध्ये वाच्यवाचकसम्बन्धः विद्यते। प्रणवेन ईश्वरः कथ्यते इति। अतः तैत्तिरीयोपनिषदि एवं वर्तते, ब्रह्मणः कोशोऽसि मेधया पिहितः इति। अर्थात् प्रणवः
ब्रह्मणः कोशः। अर्थात् प्रणवे ब्रह्म सर्वमपि निक्षिप्तमिति। अत एव प्रणवस्य माहात्म्यं सर्वदा सर्वत्र गीयते। तथा मेधया पिहितः। वस्तुतः प्रणवे तादृशं सामर्थ्यम् अस्ति इति यः जानाति सः तस्य माहात्म्यम् अनुभवति, तस्य फलम् अनुभवति। यः न जानाति तत्र तु तस्य फलमेव न भवेत्। अत एव उच्यते यस्तन्न वेद किं ऋचा करिष्यति इति। अर्थात वेदेपि अनेन मन्त्रेण कथ्यते यस्तन्न वेद किं ऋचा करिष्यति। अर्थात ऋङ् मन्त्रम् एकं स्वीकृत्य एकः योगी योगानुभवं प्राप्नुयात्, एकः शास्त्रज्ञः शास्त्ररहस्यं जानीयात्। परन्तु यः तत् न जानाति सः तं ऋङ्मन्त्रं हस्ते प्राप्यापि किं कुर्यात्। अतः स्वकीयभाग्येन एतत् सर्वं फलेत् इत्यपि तत्र दर्शितं भवति। तर्हि प्रणवः इति ईश्वरस्य वाचकः। प्रणवः इति ओङ्कारस्य किमर्थं नामकरणं? प्रणवः इत्यत्र प्रकृष्टः नवः। नवः नाम स्तुतिः, नुतिः स्तुतिः।